न्दे जगद्गुरु नारायणम् वन्दे कृष्णे व्रजप्रियं कृष्णं द्वैपायिनमवन्दे कृष्णम वन्दे प्रथासुतं सर्वमङ्गलमङ्गले शिवे सर्वागतसाधिके शरणम्बके गौरी नारायणे न विष्णुमङ्गलं गरुडध्वजमङ्गलं पुण्डलिकाक्षं मङ्गलयतनो हनीति वाचालं पङ्गुं लङ्घयतिपातममु वन्दे परमानन्दमाधवं देयं सदा परिभवग्रमभीष्टोहं दीर्धास्पदं शिवगिरिङ्ग्यं वृक्षार्थं तदकपालभवाब्दि पूतं वन्दे महापुरुषे चरनारविन्दम् विश्य मम वाच मम प्रसुतं संयोगयत्यखिल शक्तिधरस्वधाम्नम् अन्यं शस्त्रचरणशत्वंशी विभूषितवणि फलादृष्टात् पूर्णीं सुन्दरमुखातरभिन्ननेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने शंधाकारं भुजगशयनं पद्मनाभं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिवीरधानं वन्दे विष्णुं भवनं सर्वलोकैकनाथं नारायणं नमस्कृत नरं चैव नरोत्तमं देवीं सरस्वतीमू जयं समचरण सरोजं जगदने तुलसीमालाकन्दरं कञ्जनेत्रं समयविमिकाभिरमृदरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाक्रन्दं श्रीरामचन्द्रं शरणं प्रबुद्धिं मनोजगं मारुततुल्यवीगं जितेन्द्रियं बुद्धिमतं हरिष्ठम वातात्मजमुवान्नरियुक्तमुख्यम् श्रीरामदूतं शरणं प्रपद्ये नमामि सद्गुरुशन्तं सच्चिदानन्दविग्रहं पूर्णब्रह्मपुरानन्दम् ईशमळन् निवल्लवम सत्तिदानन रूपाय विश्वोत्पत्य अधेहि तमे ता पत्रविनाशाय श्रीकृष्णाय वयं नमः यम परवरजन्तमनु पीतम पेतकृत्यं द्विपायुनो विरहकातर आयुहाव उत्रीदिदन्मय दयातर वो विनेदस्तं सर्वभूतृदं मणिमान तुष्मि जय जय श्री राधा रमण जय जय नवल कृ शौर्य जय गोपी चित्त चोर प्रभु जय जय माखन चोर अलङ्कापुरी पुन्न भूमि पवित्र तीर्थे नंद तो ज्ञान राजा सुपात्र कविता महापुण्य राशि नमस्कार माधा श्री सदगुरु कथा में प्रवेश करने से पहले तारे प्रियतम का प्यारा भजन हम सब मिलके बड़े प्रेम से एक साथ गाएंगे कोई भी कंजूसी ना करियो एक साथ सब लोग भजन हरे राम हरि राम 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 हरि हरि हरे कृष्ण हरे कृष्ण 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 हरि हरी Tchau, tchau. mm आराम Little